अनुग्रह प्राप्त्यर्थं च यथाशक्ति यथाविदितद्रव्यैः यथोपचारद्रव्यैः येभिः ब्राह्मणैः सह परिवारजनैः सह मित्रजनैः सह न्यासिजनैः सह निखिलैः सह यथा संकल्पितप्रकारेण त्र्याह्निक चतुष्कुण्डात्मक जीर्णोद्धार संप्रोक्षण महोत्सव आख्यंकर्म सांगोपांगम राजगोकुल प्रतिष्ठापनादिकच्च कर्म निखिलच्च येभिः ब्राह्मणैः सह यथाशक्ति स्थिरबिम्ब चरबिम्बादि प्रतिष्ठा महोत्सव आख्यंच कर्म येभिः ब्राह्मणैः सह यथाशक्ति करिष्ये कारयिष्ये च तदङ्गम् अद्य येभिः ब्राह्मणैः सह अंकुरारोपण होमपूर्वकम् अंकुरारोपणम् तदङ्गम् यागशाला प्रवेशम् तदङ्गत्वे च मृत्तिका संग्रहणादिकम् एवमेव तदङ्गम् मृत्तिका संग्रहणादिकम् तदङ्गम् भूमिपूजनम् एतत् सर्वाङ्गत्वेन च ऋत्विग्वरणम् तदङ्गत्वेन च शान्त्यर्थम् वृद्ध्यर्थम् तुष्ट्यर्थम् अभ्युदयार्थम् मण्डपशुद्ध्यर्थम् परिकरशुद्ध्यर्थम् पात्रशुद्ध्यर्थम् भाण्डशुद्ध्यर्थम् पाकालयशुद्ध्यर्थम् मन्दिरशुद्ध्यर्थम् आत्मशुद्ध्यर्थम् च शुद्धिपुण्याहवाचनम् समानतन्त्रेण यथाशक्ति सावकाशेन अभ्युदय पुण्याहवाचनादिकं च निखिलं सांगोपांगं करिष्ये तदङ्गं रक्षाबन्धनाख्यं च कर्म श्वः करिष्यमाण कर्माङ्गत्वेन च अद्य रक्षाबन्धन प्रतिष्ठापनादिकं च कर्म यथाशक्ति ब्राह्मणैः सह करिष्ये आचार्य श्रीहस्तेन कारयिष्ये च प्रीयतां भगवान् वासुदेवः भगवतो बलेन भगवतो वीर्येण भगवतः कर्मणा भगवतः कर्म करिष्यामि भगवतः कर्म करिष्यामि शतधारं सहस्रधारम् अपरिमितधारम् अच्छिद्रम् अक्षय्यं भगवान् वासुदेवः